दशकम् 89। रमा जाने जाने यदिह तव भक्तेषु विभवो न सद्यः सम्पद्यः तदिह मदकृत्वा दशमिनां प्रशान्तिं कृत्वैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवदीये च्युतिकथा सद्य प्रसादरुषितान् विधिशङ्करादीन् केचिद्विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति बत कष्टम् अदीर्घदृष्ट्या स्पष्टं वृकासुर उदाहरणं किलास्मिन् शकुनिजः स तु नारदमेकदा त्वरिततोषमपृच्छदरीश्वरं स च दिदेशगिरीशमुपासितुं न तु भवन्तमबन्धुमसाधुषु तपस्तप्त्वा घोरं स खलु कुपितः सप्तमदिने शिरच्छित्वा सद्यः पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रं शिरसि करदानेन निधनं जगन्नाथाद्वव्रे भवति विमुखानां क्व शुभदीः मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत्सोतरुद्रं दैत्याद्भीत्यास्मदेवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तुष्णीके सर्वलोके तव पदम् अधिरोक्ष्यन्तम् उद्वीक्ष्य सर्वं दूरादेवाग्रतस्त्वं पटुवटुवपुषा तस्तिषे दानवाय भद्रं ते शाकुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करोषङ्गुलीम् अङ्गमौलौ इत्थं त्वद्वाक्यमूढः शिरसि कृतकरः सोपतच्छिन्नपातं भ्रंशो ह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन् अधिकत सत्वतां वेदितुम् अयं पुनरनादरात् उदितरुद्धरोषे विधौ हरेऽपि च जिहिंसिषो गिरिजया धृते त्वामगात् सुप्तं रमाङ्कभुवि पङ्कजलोचनं त्वां विप्रे विनिघ्नति पदेन मुदोदितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणमित्यवादीः निश्चित्य ते च सुदृढं त्वयि भक्तभावाः सारस्वता मुनिवरादतिरे विमोक्षं त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्वोच्चैकतनुमेव वयं भजामः जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिव स्तुतं विष्णो सच्चेत् परमरस निर्द्वैतवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परितापश्रान्त्यै पवनपुरवासिन् परिभजे सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।